अथ स्कान्दपुराणे रेवाखण्डे सत्यनारायणव्रतकथायाम् प्रथमोऽध्यायः एकदा नैमिषारण्ये ऋषयः शौनकादयः पप्रच्छुर्मुनयः सर्वे सूतम् पौराणिकम् खलु कृतेन तपसा किम् वा प्राप्यते वाञ्छितम् फलम् तत्सर्वम् श्रोतुमिच्छामः कथयस्व महामुने। नारदेनैव सम्पृष्टो भगवान् कमलापतिः सुरविषये यथैवाह तच्छृणध्वम् समाहिताः। एकदा नारदो योगी परानुग्रहकाङ्क्षया पर्यटन् विविधान् लोकान् मर्त्यलोकमुपागतः तत्र दृष्ट्वा जनान् सर्वान् नानाक्लेशसमन्वितान् नानायोनिसमुत्पन्नान् क्लिश्यमानान् स्वकर्मभिः केनोपायेन चैतेषाम् दुःखनाशो भवेद्ध्रुवम् इति संचिन्त्य मनसा विष्णुलोकम् गतस्तदा। तत्र नारायणम् देवम् शुक्लवर्णम् चतुर्भुजम् शङ्खचक्रगदापद्मवनमालाविभूषितम् दृष्ट्वा तम् देवदेवेशम् स्तोतुम् समुपचक्रमे नमो वाङ्मनसातीतरूपायामितशक्तये आदिमध्यान्तहीनाय निर्गुणाय गुणात्मने सर्वेषामादिभूताय भक्तानामार्तिनाशिने। श्रुत्वा स्तोत्रम् ततो विष्णुर्नारदम् प्रत्यभाषत श्रीभगवानुवाच किमर्थमागतोऽसि त्वम् किम् ते मनसि वर्तते कथयस्व महाभाग तत्सर्वम् कथयामि ते। नारद उवाच मर्त्यलोके जनाः सर्वे नानाक्लेशसमन्विताः नानायोनिसमुत्पन्ना पश्यन्ते पापकर्मभिः तत्कथम् शमयेन्नाथ लघूपायेन तद्वदा श्रोतुमिच्छामि तत्सर्वम् कृपास्ति यदि ते मयि। श्रीभगवानुवाच साधु पृष्टम् त्वया वत्सलोकानुग्रहकाङ्क्षया यत्कृत्वा मुच्यते मोहात् तच्छृणुष्व वदामि ते। व्रतमस्ति महापुण्यम् स्वर्गमर्च्येषु दुर्लभम् तव स्नेहान्मया वत्स प्रकाशः क्रियते धुना सत्यनारायणस्येदम् व्रतम् सम्यग्विधानतः कृत्वा सद्यः सुखम् भुङ्क्त्वा चामुष्मिन्मोक्षमाप्नुयात्। तच्छ्रुत्वा भगवद्वाक्यम् नारदो मुनिरब्रवीत्। नारद उवाच किम् फलम् किम् विधानम् च कृतम् केनैव तद्व्रतम् तत्सर्वम् विस्तराद् ब्रूहि कथम् कार्यम् च तद्व्रतम्। श्रीभगवानुवाच दुःखशोकादिशमनम् धनधान्यविवर्धनम् सौभाग्यसन्ततिकरम् सर्वत्र विजयप्रदम् माघे वा माधवे मासि कार्तिके वा शुभे दिने सङ्ग्रामारम्भवेलायाम् यदा क्लेशस्य सम्भवः दारिद्र्यशमनार्थम् च व्रतम् कार्यम् वरेप्सुभिः मासे मासे च कर्तव्यम् वर्षे वर्षे धवा पुनः कर्तव्यतास्ति हे विप्रयथा विभवसारतः। एकादश्याम् पूर्णिमायाम् रविसङ्क्रमणेऽपि वा व्रतम् कार्यम् मुनिश्रेष्ठसत्यनारायणस्य हि प्रातरुद्धाय नियतो दन्तधावनपूर्वकम् नित्यकर्मविधायादौ एवम् सङ्कल्पयेन्नरः भगवन् देवदेवेश सत्यनारायणम् व्रतम् त्वत्प्रियार्थम् करिष्यामि प्रसीदकमलापते। एवम् सङ्कल्प्य मध्याह्ने कृत्वा माध्याह्निकी क्रियाः सायङ्काले पुनः स्नात्वा यजेद्देवम् निशामुखे पूजागृहम् समासाद्य नानालङ्कारशोभितम् पूजास्थानविशुद्ध्यर्थम् गोमयेन विलेपयेत् ततः पञ्चविधैश्चूर्णैः रङ्गवल्लीम् प्रकल्पयेत् तस्योपरिन्यसेद्वस्त्रम् सदशम् नूतनम् दृढम्
तण्डुलन्ततर विन्यस्य तन्मध्ये कलशन्यसेत् राजतं वाताम्रमारकूटेन निर्मितम् द्रव्याभावे मार्तिकं वा वित्तसाक्ष्यं नकारयेत् तस्योपरिन्यसेद्वस्त्रं सदशं नूतनं दृढम् तस्योपरिन्यसेद्देवं सत्यनारायणं प्रभुम् कर्षमात्रसुवर्णेन तदर्थार्थेन वा पुनः प्रतिमां कारयेद्विप्रः सत्यदेवस्य सत्पतेः पञ्चामृतेन सुस्नातं मण्टपोपरि विन्यसेत् विघ्नेशः पद्मजा विष्णुः महादेवश्च पार्वती आदित्यादिग्रहाः सर्वे शक्राद्यष्टदिगीश्वराः अत्राङ्गदेवताः प्रोक्तास्तस्मादग्रे प्रपूजयेत् अग्रतः कलशे देवं वरुणं पृथगर्चयेत् गणेशप्रभृतीन् पञ्चकलशस्योत्तरे न्यसेत् तत्तन्मन्त्रैः प्राक् समाप्याम् पूजनीयाः प्रयत्नतः कलशस्य तु पश्चाद्वै ग्रहाः सूर्यपुरःसराः उदक्समाप्या संस्थाप्य पूजनीयाः प्रयत्नतः पूर्वादिदिक्षु चेन्द्रादीन् पूजयेच्छुद्धमानसः ततो नारायणं देवं कलशे पूजयेत्सुधीः चातुर्वर्ण्यैः प्रतं कार्यं स्त्रीभिर्वापि मुनीश्वरा पौराणिकैर्वैदिकैश्च मन्त्रैर्ब्राह्मणसत्तमः कल्पोक्तविधिना कुर्यात् सत्यदेवस्य पूजनम् पौराणिकैरेव मन्त्रैः कुर्यात् पूजां द्विजेतरः यस्मिन् कस्मिन् दिने मर्त्यो भक्तिश्रद्धा समन्वितः सत्यनारायणं देवं यजेच्छैवं निशामुखे ब्राह्मणैर्बान्धवैश्चैव सहितो धर्मतत्परः नैवेद्यं भक्तिना दद्यात् सपादं भक्ष्यमुत्तमम् रम्भाफलं घृतं क्षीरं गोधूमस्य च चूर्णकम् अभावे शालिचूर्णं वा शर्करा च गुडं तथा सपादं सर्वभक्ष्याणि चैकीकृत्य निवेदयेत् विप्रेभ्यो दक्षिणां दद्यात् कथां श्रुत्वा जनैः सह ततश्च बन्धुभिः सार्धं विप्रान् सप्रीतिभोजयेत् प्रसादं भक्षयेद्भक्त्या नृत्यगीतादिकं चरेत् ततश्च सुदृढं गच्छेत् सत्यनारायणं स्मरन् एवं कृते मनुष्याणां वाञ्छासिद्धिर्भवेद्ध्रुवम् विशेषतः कलियुगे लघूपायो हि भूतले इति प्रथमोऽध्यायः श्रीरमासहितसत्यनारायणस्वामिने नमः षोडशोपचारपूजां परिकल्पयामि। अथ द्वितीयोऽध्यायः सूत उवाच अथान्यत् सम्प्रवक्ष्यामि कृतं येन पुरा द्विजः कश्चित् काशीपुरे रम्ये आसीद्विप्रोतिनिर्धनः शत्रुभ्यां व्याकुलो भूत्वा नित्यं बभ्राम भूतले दुःखितं ब्राह्मणं दृष्ट्वा भगवान् ब्राह्मणप्रियः वृद्धब्राह्मणरूपस्थं पप्रच्छद्विजमातरात् किमर्थं भ्रमसे विप्रमहीं नित्यं सुदुःखितः तत्सर्वं श्रोतुमिच्छामि कथ्यतां विजसत्तमा। ब्राह्मण उवाच ब्राह्मणोति दरिद्रोऽहं भिक्षार्थं वै भ्रमे महीम् उपायं यदि जानासि कृपया कथय प्रभो। वृद्धब्राह्मण उवाच सत्यनारायणो विष्णुर्वाञ्छितार्थफलप्रदः तस्य त्वं पूजनं विप्रकुरुष्व व्रतमुत्तमम् यत्कृत्वा सर्वदुःखेभ्यो मुक्तो भवति मानवः। विधानं च व्रतस्याश्च विप्रायाभाश्च यत्नतः सत्यनारायणो वृद्धस्तत्रैवान्तरधीयत तद्व्रतं श्वः करिष्यामि यदुक्तं ब्राह्मणेन वै।
इति सञ्चिं च विप्रोऽसौ रात्रौ निद्राम् न लब्धवान्। ततः प्रातः समुद्धाय सत्यनारायणम् व्रतम् करिष्यामीति सङ्कल्प्य भिक्षार्थमगमद्विजः। एतस्मिन् दिवसे विप्रः प्रचुरम् द्रव्यमाप्तवान्। तेनैव बन्धुभिः सार्धम् सत्यस्य व्रतमाचरेत्। सर्वदुःखविनिर्मुक्त सर्वसमपत्समन्वितः बभूव सद्विजश्रेष्ठो व्रतस्यास्य प्रभावतः। ततः प्रभृतिकालम् च मासि मासि व्रतम् कृतम्। एवम् नारायणस्येदम् व्रतम् कृत्वा द्विजोत्तमः सर्वपापविनिर्मुक्तो दुर्लभम् मोक्षमाप्तवान्। व्रतमेतद्यदा विप्रः पृथिव्याम् सङ्करिष्यति तदैव सर्वदुःखम् च मनुजस्य विनश्यति। श्रूत उवाच एवम् नारायणेनोक्तम् नारदाय महात्मने। मया तत्कथितम् विप्राः किमन्यामिवः। ऋषयः उवाच तस्माद्विप्राच्छ्रुतम् केन पृथिव्याम् चरितम् मुने। तत्सर्वम् श्रोतुमिच्छामः श्रद्धास्माकम् प्रजायते। सूत उवाच शृणुध्वम् मुनयः सर्वे व्रतम् केन कृतम् भुवि। एकदा सद्विजवरो यथा विभवविस्तरैः बन्धुभिस्वजनैः सार्धम् व्रतम् कर्तुम् समुद्यतः। एतस्मिन्नन्तरे काले काष्ठक्रेता समागतः। बहिः काष्ठानि संस्थाप्य विप्रस्य गृहमाययौ तृष्णया पीडितात्मा च दृष्ट्वा विप्रकृतम् व्रतम् प्रणिपत्य द्विजम् प्राह किमिदम् क्रियते त्वया। कृते किम् फलमाप्नोति विस्तराद्वद मे प्रभो। विप्रभुवाच सत्यनारायणस्येदम् व्रतम् सर्वेऽप्सितप्रदम्।